जड जड प्रजड गग गग बब बब वन्दय वन्दय घातय घातय। ओम गुं अघोरास्त्राय हुं भट् स्वाहा। ओम स्फुर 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 घोर घोर धर धनुरूप धनुरूप जड जड प्रजड गग गग बब बब वन्दय वन्दय घातय घातय। ओम गुं अघोरास्त्राय हुं भट् स्वाहा। ओम स्फुर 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 घोर घोर धर धनुरूप धनुरूप जड जड प्रजड गग गग बब बब वन्दय वन्दय घातय घातय। ओम गुं अघोरास्त्राय हुं भट् स्वाहा। ओम स्फुर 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 घोर घोर धर धनुरूप धनुरूप जड जड प्रजड गग गग बब बब वन्दय वन्दय घातय घातय। ओम गुं अघोरास्त्राय हुं भट् स्वाहा। ओम श्रीं बं सुं हुं भट् पाशुपतास्त्राय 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 स्वाहा। ओम हर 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 शिवास्त्राय हुं भट् स्वाहा। ओम क्रीं प्रत्यंगिरास्त्राय हुं भट् स्वाहा। ओम नमः कृष्णवाससे सिंहवदने महावदने महाभैरवी सर्वशत्रुकर्म विद्वांसिनी परमन्त्रदेदिनी सर्वभूततमन्नी सर्वभूतान् वन्द वन्द सर्वविघ्नान् सिन्धि सिन्धि सर्वव्याधि निकृन्द निकृन्द सर्वदुष्टान् पक्ष पक्ष। ओम क्रीं शं पक्ष ज्वालादिक्वे करालवक्त्रे करालवंश्रे प्रत्यंगिरे सं क्रीं हुं भट् स्वाहा। ओम ह्रीं கிளிகிளி சுதாயே கும்பட் ஸ்வாஹா। ஓம் கிரீம் கிரிகிரி குமாரிகானே கும்படே ஸ்வாஹா। ஓம் ஸ்ரீகாயஸ்திராய கும்படே ஸ்வாஹா। ஓம் ஸ்ரீகாயஸ்திராய கும்படே ஸ்வாஹா। ஓம் சிவ அஸ்திராய வித்மகே கலா நலாத தீமஹே தன்னோ அஸ்திர பிரச்சோதயாதே ஸ்வாஹா। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकालाग्नि कालाय कालाग्नि रुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन् महादेवाय नमो नमः स्वाहा। धन्मकेशाय विद्महे वाक्विशुद्धाय धीमहि तन्नो शिव प्रचोदयात् स्वाहा। ओम हर हर नमः पार्वती पतये हर हर महादेव। लघुवाराध्यम्बिका देव्याः इति पंचमी शुक्लपक्ष पंचमी जपहोमे ஏககாலே பூர்ணாகுதி காலஹ. அப்படியே எல்லாரும் எந்திரிச்சு.